योगेच्छाय नमः। ओम योगभयाय नमः। ओम बीजाय नमः। ओम बीजकत्रे नमः। अनुताय नमः। ओम बलाय नमः। ओम हितेशाय नमः। ओम संकल्पाय नमः। ओम गौतमाय नमः। ओम शंकराय नमः। ओम दंभाय नमः। ओम दंभाय नमः। ओम केशवाय नमः। ओम विश्वाय नमः। ओम भास्कराय नमः। ओम कल्ये नमः। ओम लोकत्रे नमः। ओम पशुपते नमः। महाकत्रे नमः। अनुध्याय नमः। अचलाय नमः। ओम परब्रह्मणे नमः। ओम बलवते नमः। ओम शक्राय नमः। ओम नित्ये नमः। ओम अनित्ये नमः। शुद्धात्मने नमः। ओम मान्याय नमः। ओम शुद्धाय नमः। ओम गदगताय नमः। ओम प्रसद्याय नमः। कृष्णाय नमः। ओम दर्पणाय नमः। ओम अत्रिजिते नमः। ओम वेदकराय नमः। ओम मंत्रकराय नमः। ओम विदुषे नमः। सममस्ताय नमः। महामहिनाश्ने नमः। महाघोराय नमः। ओम वशने नमः। ओम कराय नमः। ओम अग्निज्वलाय नमः। ओम महाजलाय नमः। ओम अतिध्रुमाय नमः। ओम होताय नमः। ओम हवशे नमः। कृष्णाय नमः। शक्राय नमः। वचिष्णे नमः। ओम कृष्णाय नमः। ओम नीलाय नमः। अनंताय नमः। ओम शोभनाय नमः। निगृह्याय नमः। स्वस्तिजाय नमः। स्वस्ति भवाय नमः। ओम भगवे नमः। ओम भाकराय नमः। ओम लघवे नमः। उदंग्याय नमः। ओम आज्ञाय नमः। मागरफलाय नमः। कृष्णफलाय नमः। सुमन्याय नमः। प्रतिर्मित्याय नमः। ओम महापदाय नमः। ओम आस्थाय नमः। ओम महाकायाय नमः। ओम महायशे नमः। ओम महामुग्ने नमः। महामात्राय नमः। महानेत्राय नमः। निर्भ्याय नमः। ओम महान्त्याय नमः। महाकलाय नमः। मुगर्याय नमः। ओम मानवे नमः। मानसाय नमः। महाकम्बे नमः। महागिर्वाय नमः। शमशान भाजे नमः। ओम महावश्ये नमः। महाशक्राय नमः। अंतरात्मे नमः। ओम इल्याय नमः। ओम लम्याय नमः। ओम लक्षाय नमः। ओम मामायाय नमः। ओम पयोनिधे नमः। महादंताय नमः। महादुष्टाय नमः। महाज्याय नमः। महामुखाय नमः। ओम महांताय नमः। महारूमे नमः। महाकेशाय नमः। महाजटाय नमः। ओम प्रसन्नाय नमः। ओम प्रसिद्धाय नमः। ओम प्रत्याय नमः। ओम कीर्तियाय नमः। ओम स्नेहाय नमः। अंतशाय नमः। ओम अजिताय नमः। ओम महामुने नमः। ओम वृक्षराय नमः। ओम पृथ्वी नमः। ओम अल्लाय नमः। वायुवायनाय नमः। ओम गल्ले नमः। मेरुधाम्ने नमः। देवाधिपत्ये नमः। अदृश्याय नमः। ओम संस्याय नमः। ओम यजुपद्वाय नमः। ओम गुहाय नमः। ओम पत्रिकाय नमः। विष्णुयाय नमः। गोवर्धाय नमः। ओम प्रसिद्धाय नमः। अगल्याय नमः। ओम सुदक्षाय नमः। ओंकाराय नमः। ओम प्रियाय नमः। ओम सर्वाय नमः। ओम कंकाय नमः। ओम रसास्ने नमः। ओम नाभ्ये नमः। ओम नंदिकराय नमः। ओम भवाय नमः। ओम वत्से नमः। ओम ईश्वराय नमः। ओम दासाय नमः। ओम कृष्णाय नमः। ओम अघाय नमः। ओम यगाय नमः। ओम सत्याय नमः। ओम नताय नमः। ओम कल्ये नमः। ओम कालाय नमः। ओम मकराय नमः। कालपुष्टाय नमः। ओम सकलाय नमः। ओम गलकराय नमः। भगवत बाबा श्री नमः। ओम भस्मशाय नमः। भस्मगोत्रे नमः। भस्मभूताय नमः। ओम सर्वे नमः। ओम गणाय नमः। ओम लोकपालाय नमः। ओम लोकलाय नमः। ओम महात्मे नमः। ओम सर्वपुष्टाय नमः। ओम शुक्लाय नमः। ओम त्रिशूलाय नमः। ओम स्वप्नाय नमः। ओम तुच्छे नमः। तुष्याय नमः। ओम आसिस्थाय नमः। ओम प्रियस्थाय नमः। विश्वकपोटे नमः। ओम वराय नमः। ओम विसर्जाय नमः। तमुष्याय नमः। ओम मुद्याय नमः। ओम सत्याय नमः। ओम कपल्ये नमः। ओम कपिशाय नमः। ओम शुक्लाय नमः। ओम आयसे नमः। ओम पराय नमः। ओम अपराय नमः। ओम गंधर्वाय नमः। ओम आदित्य नमः। ओम कष्टाय नमः। शिवाक्रियाय नमः। ओम सुदर्शाय नमः। पृथ्व्याय नमः। ओम देवाय नमः। ओम अंकरणे नमः। सूर्याय नमः। कुबेराय नमः। महाक्रोधाय नमः। कोसलेशे नमः। ओम कलशाय नमः। ओम उग्राय नमः। ओम पंचराय नमः। ओम पंचाय नमः। ओम पंचदाय नमः। ओम नृत्याय नमः। ओम प्रजाय नमः। ओम आयुने नमः। ओम स्वादे नमः। ओम मल्लाय नमः। ओम मल्लाय नमः। ओम बंधनाय नमः। ओम मंत्रे नमः। चंदोषाय नमः। प्रजाते नमः। ओम सकलाय नमः। महादिष्टाय नमः। वायुधाय नमः। वैविध्याय नमः। ओम सर्व्याय नमः। ओम चंद्राय नमः। बोलो आनंदेश्वर भगवान की जय। बोल काशी विश्वनाथ की जय। बोल खंडेश्वर बाबा की जय। बोल सिद्धनाथ बाबा की जय। बोल नागेश्वर बाबा की जय। खेरेश्वर बाबा की जय। बोल अमित बाबा भोलेनाथ की जय। बोल कालों के काल महाकाल की जय। बोल काशी विश्वनाथ की जय। हर हर महादेव, हर हर महादेव। ओम शंकराय नमः। ओम शंकराय नमः। ओम अदनाय नमः। ओम शाय नमः। महादेवाय नमः। कृष्णदेवाय नमः। कान्ये नमः। नैपुण्याय नमः। नैलव्याय नमः। ओम चित्ताय नमः। ओम देवपत्ये नमः। ओम पत्ये नमः। ओम युग्मये नमः। ओम युग्मावे नमः। ओम देवाय नमः। ओम अर्काय नमः। ओम उदयाय नमः। ओम ध्रुवाय नमः। ओम हराय नमः। ओम हराय नमः। नाथे नमः। प्रतिष्ठाय नमः। आनंद, हाथ लगा लगाओ। सिद्धाते नमः। सिद्धाय नमः। सर्वोमे नमः। सर्वोमे नमः। महाबलाय नमः। वन्याय नमः। अदन्याय नमः। ओम देवाय नमः। महारथाय नमः। निर्भयाय नमः। ओम भीमाय नमः। ओम मंत्राय नमः। ओम वृक्षाय नमः। ओम वृक्षाय नमः। रघुराय नमः। रमण्याय नमः। त्रिपदे नमः। ओम मूलाय नमः। वृक्षाय नमः। अमृताय नमः। नित्याय नमः। सर्वनिधे नमः। अरुणाय नमः। अधिरोधाय नमः। निर्धारे नमः। पायस्ये नमः। त्यनुत्याय नमः। महाकल्पाय नमः। ओम योगाय नमः। ओम युक्तराय नमः। महाल्पाय नमः। महागणाय नमः। ओम मदाय नमः। व्याख्याय नमः। ओम पादाय नमः। ओम गंधाय नमः। अलोकाय नमः। गोपालाय नमः। महाबालाय नमः। चतुष्कृष्णाय नमः। कृतिकारूपाय नमः। ओम दुर्गाय नमः। ओम समृद्ध्याय नमः। बोल आनंदेश्वर भगवान की जय। बोल खंडेश्वर बाबा की जय। बोल सिद्धनाथ बाबा की जय। बोल नागेश्वर बाबा की जय। बोल खेरेश्वर बाबा की जय। बोल हमीरपुर वाले भोलेनाथ की जय। बोल काशी विश्वनाथ की जय। बोल कालों के कहा महाकाल की जय। बोल सेतुबंध रामेश्वर भगवान की जय। बोल योगेश्वर बाबा की जय। हर हर महादेव, हर हर महादेव, हर हर महादेव। हर हर महादेव। ओम त्रिनेत्राय नमः। ओम विजयाय नमः। ओम मणिविधाय नमः। ओम जगधराय नमः। ओम विधवे नमः। ओम पृथ्व्याय नमः। ओम शिवाय नमः। ओम सराय नमः। सरिताय नमः। ओम सहाय नमः। विघ्नाय नमः। कुबेराय नमः। सुधराय नमः। महाधनसे नमः। सर्वते नमः। अर्जुनाय नमः। अनंतभावे नमः। मकलाय नमः। कृष्णाय नमः। कौशल्याय नमः। कस्ते नमः। न्याय नमः। ओम महते नमः। ओम सत्याय नमः। ओम नमः रुद्राय नमः रुद्राय नमः ओम मुण्डाय नमः बहुरूपाय नमः ओम वृक्षाय नमः ओम दण्डिने नमः ओम नमः रुद्राय नमः दत्ताय नमः शिवाय नमः ओम ऋषे नमः सूर्याय नमः सत्रे नमः सत्तमे नमः कृष्णाय नमः करुणाय नमः ओम पूर्वे नमः पश्चिमे नमः सूर्याय नमः सूर्याय नमः। ये और देवर नहीं था तो बहुत चढ़ाने दे, ज्यादा ज्यादा चढ़ा। तुम्हें पता नहीं थके ना कल कितने होंगे। दीदी आराम से बैठी है। ओम तत्वे नमः तत्वाय नमः ओम माताय नमः ओम पताय नमः ओम गंगाय नमः ओम कल्ये नमः ओम कसे नमः ओम लवभ्यो नमः ओम माताभ्यो नमः दभ्यो नमः दभ्यो नमः सिद्धाय नमः कविजाय नमः इंद्रियाय नमः इंद्रियाय नमः ओम सत्य नमः ओम अस्ते नमः ओम भक्त्याय नमः ओम भक्त्याय नमः ओम पित्रे नमः ओम मात्रे नमः गणाय नमः भगवाय नमः चंद्राय नमः रुद्राय नमः रुद्राय नमः ओम रुद्राय नमः ओम हस्ताय नमः ओम कुकाय नमः अगस्त्ये नमः देवसुनात्रे नमः देवसुपाराय नमः देवसुरूपे नमः ओम देवाय नमः देवसुकृत्याय नमः देवसुमहामत्राय नमः देवसुकृत्याय नमः देवसुकृत्याय नमः देवसुगगे नमः देवसिद्ध्याय नमः देवस्ये नमः और जोर से। देवसुर्याय नमः नमः बोला, नमः नहीं बोला। आवाज नहीं आई। सोनाय नमः ओम वज्रे नमः भवाय नमः ओम प्रियाय नमः ओम गुहाय नमः ओम दंताय नमः।